देवनं च दिशोरिजा आत्मानमरणं कृत्वा प्राणवंशोत्तरारणं ज्ञाननिर्मितनाभ्यासात् देवं प्रज्वालयाम्यहम् ॐ आगमार्तन्तु देवानां गमनार्तन्तु रक्षसां कुरुगन्धारवं तत्र देवताह्वानलांशनम् ॐ देवीं वाचमदनयन्त देवाः तां विश्वरूपाकटवो वदन्ति सा नो मन्द्रे च मूर्तिं दहानादेनुर्वागुत्मानुपसत्वदहितो अयं मुहूर्तस्तु मुहूर्तोऽस्तु ॐ तदेव लग्नं सुदिनं तदेव ताराबलं चन्द्रबलं तदेव विद्याबलं दैवबलं तदेव लक्ष्मीपदेन्द्रियकं स्मरामि ॐ यस्य वो नाम रोहाभ्यां या देवी सर्वमङ्गला तयोः संस्मरणात् पुंसां सर्वतो जयमङ्गलं यत्र योगेश्वर कृष्ण यत्र भाद्भोद्धनुद्धरः तत्तस्यैर्विजयो भूतिर्ध्रुवानीतिर्मतिर्मम ॐ श्रुते सकलकल्याणभाजनं यत्र जायते पुरतस्तमजं नित्यं व्रजामि शरणं हरिं सर्वदा सर्वकार्येषु नास्ति तेषाममङ्गलं येषां हृदिस्थो भगवान् मङ्गलायतनं हरिः लाभस्तेषां जयस्तेषां वृतस्तेषां पराभवः येषामिन्दीवरस्याम हृदयस्थो जनार्दनः ॐ आवदानभर्तारं धातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम् ॐ सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके देवी नारायणे नमोस्तुते ॐ श्रीलक्ष्मीनारायणाभ्यां नमः ॐ श्री उमामहेश्वराभ्यां नमः ॐ श्रीवाणीहिरण्यगर्भाभ्यां नमः ॐ श्री सतीपुरन्दराभ्यां नमः ॐ श्री अरुन्धतीवसिष्ठाभ्यां नमः ॐ श्री सीतारामाभ्यां नमः ॐ श्री मातापितृभ्यो नमः ॐ श्री गुरुचरणारविन्दाभ्यां नमः ॐ सर्वेभ्यो महाजनेभ्यो नमः ॐ अवक्रामन्तो भूताद्यः सर्वे ते भूमिभारक एते चेमविरोधेन ब्रह्मकर्मसमारभे अवसर्पन्तु ये भूता भूमिसंस्थिताः ते भूता विघ्नकर्तारः ते गच्छन्तु शिवाज्ञया ॐ केशवाय स्वाहा ॐ नारायणाय स्वाहा ॐ माधवाय स्वाहा ॐ गोविन्दाय नमः केशवाय स्वाहा नारायणाय स्वाहा माधवाय स्वाहा गोविन्दाय नमः सर्वावस्थां गतो दिवा तस्मरेत् पुण्डरीकाक्षं शिवाभ्यां तारकशुचिः ॐ ओम गोविंदाय नमः ओम विष्णवे नमः ओम मधुसूदनाय नमः ओम त्रिविक्रमाय नमः ओम वामनाय नमः ओम श्रीधराय नमः ओम ऋषिकेशाय नमः ओम ब्रह्मनाभाय नमः ओम दामोदराय नमः ओम संकर्षणाय नमः ओम वासुदेवाय नमः ओम प्रद्युम्नाय नमः ओम अनिरुद्धाय नमः ओम पुरुषोत्तमाय नमः ओम अदौक्षिजाय नमः ओम नारसिंहाय नमः ओम अच्युताय नमः ओम जनार्दनाय नमः ओम उपेन्द्राय नमः ओम हरये नमः ओम श्रीकृष्णाय नमः ओम श्रीकृष्णपरब्रह्मणे नमः ओम प्रणवस्य ब्रह्मऋषिः ओम परमात्मा देवता देवी गायत्री छन्दः प्राणायामे विनियोगः ओम भूः ओम भुवः ओम गोः ओम भूः ओम भुवः ओम सत् ओम स्वः ओम महः ओम जनः ओम तपः ओम सत्यम् ओम तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ओम आबुद्ध्योतिरसोऽमृतं ब्रह्म भूर्भुवस्सुवरोम् मम उपात्त समस्त दुर्दक्षे द्वारा महाविष्णुराज्ञया प्रवर्तमानस्य राज्यब्रह्मणः सिद्धेपदार्थे श्वेतवराह कल्पे वयोस्वतमन्वन्तरे कलियुगे प्रथमपादे जम्बूद्वीपे भरतवर्षे भरतखण्डे मेरोः दक्षिणदिग्भागे श्रीशैलस्य आग्नेयप्रदेशे श्रीकृष्णाकावेर्यो मध्यप्रदेशे श्री गौरीक्षेत्रे मंगलसन्निधौ समस्त देवता गोब्राह्मण हरिहर सन्निधौ अस्मिन् वर्तमान व्यवहारिक चंद्रमानेन विश्वावसुनाम संवत्सरे श्रावणमासे शुक्लपक्षं पंचमी तिथौ भौमवासरे श्रीमत गोत्रं చెప్పండి रामरेड्डी वंशोद्भवस्य कुलपालगोत्रं यजमानस्य रामरेड्डी अनादिरेड्डी नामधेयस्य धर्मदेश सरस्वतम नामधेयस्य कुमारस्य
सुब्बारेड्डी नामधेयस्य धर्मपत्न्यस्य कविता नामधेयस्य मनस्विनी नामधेयस्य भवतेश्वरेड्डी नामधेयस्य सुब्रह्मण्यरेड्डी नामधेयस्य धर्मपत्न्यस्य श्रीजिता नामधेयस्य शरिष्मा नामधेयस्य शान्वी नामधेयस्य कृतिकेश्वरेड्डी नामधेयस्य सकुटुम्बानां नामधेयस्य धर्मपत्न्यस्य सुचित्रा नामधेयस्य कुमारस्य नामधेयस्य ईशा नामधेयस्य हर्षित कुमारेड्डी नामधेयस्य सकुटुम्बानां नामधेयस्य यजमानस्य नामधेयस्य कुमारस्य श्रीनिवासरेड्डी नामधेयस्य धर्मपत्न्यस्य कल्पनानाम्याः कुमारस्य श्यामचन्द्रेड्डी नामधेयस्य क्षेमस्थैर्य विजय अभय आयुरारोग्यैश्वर्याभिवृद्ध्यर्थं धर्मार्थकाममोक्षसद्विविधफलपुरुषार्थसिद्ध्यर्थं प्रतिबन्धरहितात्मभूतसिद्ध्यर्थं श्रीगुरुप्रसादसिद्ध्यर्थम् अस्माकं भक्तिज्ञानवैराग्यसिद्ध्यर्थं निष्कामकर्मयोगसिद्ध्यर्थं निखिलप्रजानाम् अन्तःकरणशुद्ध्यर्थं विश्वकल्याणार्थम् अस्य भगवतो देवदेवस्य देवता सार्वभौमस्य अगणितानेक दिव्यावतारस्य आदिमध्यान्तरस्य सकलभुवनसंरक्षणविचक्षणस्य सृष्टिस्थितिसंहारतिरोधानानुग्रहकारकस्य श्री मंगलगौरी नियमेन संभवुद्धिघोषारैश्च यावशक्तिध्यान आवाहनादि श्री मंगलगौरी षोडशोपचार पूजां करिष्ये अधिसमाप्त्यर्थं श्री महागणपति पूजां करिष्ये तदङ्गत्वेन कलशाराधनं करिष्ये गणानां त्वा गणपतिगं हवामहे कविं कवीनामुपमश्रवस्तमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पदमानसं प्रणो देवी सरस्वती वाचि बिल्वाजनीवती धेनाम विद्यवतो श्रीगणेशाय नमः सरस्वत्यै नमः श्रीगुरुभ्यो नमः हरिः ओम् ओम अगजानन पद्माकं गजाननमहर्निशं अनेकदन्तं भक्तानाम् एकदन्तमुपास्महे एकदन्तं चोर्पकर्णं गजवक्त्रं चतुर्भुजं पाशाङ्कुशधरं देवं ध्यायेत् सिद्धिविनायकम् ओं श्रीमहागणाधिपतये नमः ध्यायामि ओं श्रीमहागणाधिपतये नमः आवाहयामि महागणाधिपतये नमः नवरत्नगजसिंहासनं समर्पयामि ओं श्री महागणाधिपतये नमः आदयोः पाद्यं समर्पयामि ओं श्री महागणाधिपतये नमः हस्तयोः अर्घ्यं समर्पयामि ओं श्री महागणाधिपतये नमः मुखे आचमनीयं समर्पयामि ओं श्री महागणाधिपतये नमः शुद्धोदकं समर्पयामि स्नानानन्तरं शुद्धाचमनीयं समर्पयामि ओं श्री महागणाधिपतये नमः वस्त्रयुग्मं समर्पयामि ओं श्री महागणाधिपतये नमः यज्ञोपवीतं समर्पयामि ओं श्री महागणाधिपतये नमः गन्धं धारयामि ओं श्री महागणाधिपतये नमः अक्षतां समर्पयामि पूजयामि ओं एकदन्ताय नमः ओं कपिलाय नमः ओं गजकर्णकाय नमः ओं लंबोदराय नमः ओं विकटाय नमः ओं विघ्नराजाय नमः ओं गणाधिपाय नमः ओं धूमकेतवे नमः ओं गणाध्यक्षाय नमः ओं बालचन्द्राय नमः ओं गजाननाय नमः ओं मुक्ततुण्डाय नमः ओं शूर्पकर्णाय नमः ओं हेरम्बाय नमः ओं स्कन्दपूर्वजाय नमः ओं सिद्धिविनायकस्वामिने नमः ओं श्री महागणाधिपतये नमः परिमलपत्रपुष्पाक्षितां समर्पयामि ओं श्री महागणाधिपतये नमः ओं श्री महागणाधिपतये नमः दीपं दर्शयामि देवानन्तरं शुद्धाचमनीयं समर्पयामि महागणाधिपतये नमः गोमाग्रापयामि अधिपतये नमः नैवेद्यं निवेदयामि ओ भुवस्वः ओं तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो न प्रचोदयात् सत्यं त्वत्तेन परिशंसामि अमृतमस्तु अमृतोमस्तरणमसि स्वाहा ओं प्राणाय स्वाहा ओं अपानाय स्वाहा ओं व्यानाय स्वाहा ओं उदानाय स्वाहा ओं समानाय स्वाहा ओं ब्रह्मणे स्वाहा मध्ये मध्ये पानीयं समर्पयामि अमृताभिधानमचोत्तराभोषणं समर्पयामि हस्तौ प्रक्षालयामि पादौ प्रक्षालयामि मुखे आचमनीयं समर्पयामि ओं श्री महागणाधिपतये नमः ताम्बूलं समर्पयामि श्री महागणाधिपतये नमः सुलक्षणताम्बूलं समर्पयामि
ఓం న తత్ర సూర్యో భాతి న చంద్రతారకం నయమా విద్యతో భాతి హుతో యమగ్నిః తమేవ భాంతిం హనుభాతి సర్వం తస్య మాసా సర్వమిదం విభాతి. ఓం శ్రీ మహాగణాధిపతయే నమః. నీరాజనం సమర్పయామి. శ్రీ మహాగణాధిపతయే నమః. నారికేళం సమర్పయామి. నీరాజనం శ్రీ మహాగణాధిపతయే నమః. నీరాజనం ఓం తత్పురుషాయ విద్మహే వక్రతుండాయ ధీమహి తన్నో దంతి ప్రచోదయాత్. ఓం శ్రీ మహాగణాధిపతయే నమః. మంత్రపుష్పాణి సమర్పయామి. కాని చ పాపాని జన్మాంతర్కృతాని చ తాని తాని ప్రణశ్యంతి ప్రదక్షిణ పదే పదే. అన్యదా శరణం నాస్తి త్వమేవ శరణం మమ. తస్మాత్ కారుణ్యభావేన రక్ష రక్ష గణాధిపా. మహాగణాధిపతయే నమః. ఆత్మప్రదక్షిణ నమస్కారాన్ సమర్పయామి. ఓం శ్రీ మహాగణాధిపతయే నమః. సాష్టాంగ నమస్కారం కరోమి. శ్రీ మహాగణాధిపతయే నమః. ఛత్రం ఆచాదయామి. ఓం శ్రీ మహాగణాధిపతయే నమః. చామరాభ్యాం వీజయామి. ఓం శ్రీ మహాగణాధిపతయే నమః. గీతం శ్రావయామి. ఓం శ్రీ మహాగణాధిపతయే నమః. అశ్వాన్ ఆరోహయామి. ఓం శ్రీ మహాగణాధిపతయే నమః. గజాన్ ఆరోహయామి. ఓం శ్రీ మహాగణాధిపతయే నమః. ఆందోళికాం ఆరోహయామి. ఓం శ్రీ మహాగణాధిపతయే నమః. సమస్త రాజోపచార దేవోపచార భక్త్యోపచార శక్త్యుపచార పూజా సమర్పయామి. సర్వభావే అర్చితాన్ సమర్పయామి. ఓం వక్రతుండ మహాకాయ కోటి సూర్య సమప్రభ నిర్విఘ్నం కురు మే దేవ సర్వకార్యేషు సర్వదా. ఓం శ్రీ మహాగణాధిపతయే నమః. ప్రార్థనా నమస్కారాన్ సమర్పయామి. అనయా ధ్యాన వాహనాది షోడశోపచార పూజయా చ భగవాన్ సర్వాత్మిక సర్వం శ్రీ మహాగణాధిపతి సుప్రేత సుప్రసన్నో వరదో భవతు. కృష్ణార్పణమస్తు. ఓం శ్రీ మహాగణాధిపతయే నమః. ఓం శ్రీ మహాగణాధిపతి శిరసా గృహ్ణామి. పూర్వం చేసిన శ్రీ మహాగణాధిపతయే నమః. యథాస్థానే ప్రతిష్టాపయామి. క్షేమాయ పునరాగమనాయ చ. శ్రీ మహాగణాధిపతయే నమః. ఉపచార పూజా సమర్పయామి. పూర్వోక్త ఏవం గుణం విశేషణ విశిష్టాయాం శుభతిథౌ మమ మనోవాంఛాఫలసిద్ధ్యర్థం శ్రీ గౌరీ దేవత ఉద్దేశ్య శ్రీ గౌరీ దేవత. ఓం శ్రీ మహాగణాధిపతయే నమః. సకలోపచార పూజాం సమర్పయామి. ఓం పూర్వోక్త ఏవం గుణ విశేషణ విశిష్టాయాం శుభతిథౌ మమ మనోవాంఛాఫలసిద్ధ్యర్థం శ్రీ గౌరీ దేవత శ్రీ మంగళగౌరీ దేవతాముద్దేశ్య శ్రీ మంగళగౌరీ దేవతాభిర్యర్థం యావచ్చిత్తి ధ్యానవాహనాది షోడశోపచార పూజాం కరిష్యే. ఓం అగునీతే పునరస్మానుశిక్షో పునః ప్రాణమే మనో దేహి భోగం జ్యోత్స్యేమ సూర్యముచ్చరంతమ మనుమతే మృడయాన స్వస్తి. అమృతం వై ప్రాణామృతమాప ప్రాణానేవ యథాస్థానముపౌహయతే. శ్రీ మంగళగౌరీం సాంగాం సాయుధం వాహనం సశక్తి ప్రతిపుత్ర పరివాహ సమేతం శ్రీ మహాగౌరీ దేవత ఆవాహయామి. స్థాపయామి పూజయామి. శిరోభవరదో భవ సుప్రసన్నో భవ సుతరాసనం కురు. ఓంకారమవిపినమయూరీ మాద్యామంతర్విభావయేద్గౌరీం. మహాదేవి శివాయై సతతం నమః. యై భద్రాయై నియతాః ప్రణతః గౌరీ పద్మా సఖీ మేధా సావిత్రి విజయాఢ్యా దేవసేనాత్పదా స్వాహా మాతరో లోకమాతరః. ధృతి తుష్టిరాత్మనః కులదేవతా బ్రహ్మా మహేశ్వరీ చైవ కౌమారీ వైష్ణవీ తథా వారాహి చైవ చంద్రాణి చాముండా సప్తమాతరః. మహాగౌర్యై నమః ధ్యాయామి.
देवीं वरदां शङ्करप्रियां लम्बोदरस्य जननीं गौरीम् आवाहयाम्यहं श्रीमहागौर्यै नमः आवाहयामि। भवानी त्वं महादेवी सर्वसौभाग्यदायिनी अनेकरत्नसंयुक्तमासनं प्रतिगृह्यतां श्रीमहागौर्यै नमः नवरत्नखचितसिंहासनं समर्पयामि। चेतलं दिव्यं नानागन्धशिवासितं पाद्यं गृहाण देवेसि महागौरी नमोऽस्तुते श्रीमहागौर्यै नमः पादयोः पाद्यं समर्पयामि। श्री पार्वती महाभागे शंकरप्रिया जयवादिनी अर्घ्यं गृहाण कल्याणी भद्रासह पत्युव्रते श्री महागौर्यै नमः हस्तयोः अर्घ्यं समर्पयामि। गंगातोयं समानीतं सुवर्णकलशे स्थितम् आचम्यतां महाभागे रुद्रेण सहिते नखे श्रीमहागौर्यै नमः मुखे आचमनीयं समर्पयामि। मधुपर्कं कांस्येन विहितो दधिमध्याज्य संयुतः मधुपर्को मया नीतः पूजार्थं प्रतिगृह्यतां श्रीमहागौर्यै नमः मधुपर्कं समर्पयामि। पंचामृतं मया नीतं पयोदधिघृतं मधु शर्करया मया युक्तं स्नानार्थं प्रतिगृह्यतां श्रीमहागौर्यै नमः पंचामृतस्नानं समर्पयामि। सहनावतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ओम शान्ति शान्ति शान्तिः। मेधासूक्तम् ओम मेधा देवी रुषमानान आगाद्विश्वासी भद्रा सुमनस्य माना त्वया जुष्टा नदमाना दुरुक्तान् बृहद्देव विदिते सुवीराः त्वया जुष्टहृष्यद्भवति देवि त्वया ब्रह्मागतश्रीरुतत्वया त्वया जुष्टित्रं विन्दते वसुसानो जुषस्वद्रविणो न मेदे मेधां महीन्द्रो दधातु मेधां देवी सरस्वती मेधां मे अश्विना बुभावा दत्तां पुष्करस्सजा अप्सरासु तया मेधा गन्धर्वेषु च यन्मनः दैवी मेधा सरस्वती सामां मेधा सुरभिर्विश्वता विश्वाहा आमां मेधा सुरभिर्विश्वरूपा हिरण्यवर्णा जगती जगम्या पूज्यस्वती वयसा बिम्बमाना सामां मेधा सुप्रदीता दुषन्तां मयि मेधां मयि व्रजां मयि नित्येजो ददातु मयि मेधां मयि प्रजां मयीन्द्र इन्द्रियं ददातु मयि मेधां मयि प्रजां मयि सूर्यो भराजो दधातु। ओम हंसाय विद्महे परमहंसाय धीमहि तन्नो हंसः प्रचोदयात्। ओम शान्ति शान्ति शान्तिः। ओम जातवेदसे सुनवम सोममराठीयतो निदहाति वेदः तनः पर्षदति दुर्गाणि विश्वानावेव सिन्धुं दुरितात्यग्निः तामग्निवर्णां तमसा जल्वन्तीं वैरोचनं कर्मफलेषु दुष्टां दुर्गां देवीं शरणमहं प्रपद्ये सुचरचरणे नमः। अग्ने त्वं पारयानव्यो अस्मान् स्वस्तिर्भरति दुर्गाणि विश्वा ओच्चपृथ्वी बहुलान उर्वी भवातोकायतायाय शम्योः विश्वानि नो दुर्गः जातवेदः सिन्धुं न नावादुरितातिहर्षि अग्ने अस्ति वन्मनसा गृणानो अस्माकं बोध्यविधातनूनां प्रतनाजितकं सहमानमुग्रमग्निवं हुवेम परमात्सदस्तात् स नः पर्षदति दुर्गाणि विश्वाक्षामद्धेवो अधिदुरितात्यग्निः रत्नोचिकमीभ्यो अध्वरेषु शनावनाश्चत्कोतानव्यस्यतस्ति त्वं जाग्नेतनुवं विप्रयस्वास्त्वभ्यं शसौभगमायजस्व गोविर्जुष्टमयुजो निषिक्तं तवेन्द्रः विष्णोरनुसंशरेम
नागस्य वृष्टमपि संवसानो वैष्णवीं लोक इह मारयन्ताम् ॐ कात्यायनाय विद्महे कन्याकुमारि धीमहि तन्नो दुर्गः प्रचोदयात् ॐ शान्ति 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 ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्ययीं लक्ष्मीं जातवेदो महावः ताम् आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं विन्देयं गामस्वं पुरुषानहम् अश्वपूर्वां रथमध्यां हस्तिनादप्रबोधिनीं श्रियं देवीमुपहये श्रीर्मा देवीर्जसतां तां सोऽस्मितां हिरण्यप्राकारां वाराद्रां ज्वलन्तीं गृहां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपौहये श्रियं चन्द्रां प्रभासां यशसा ज्वलनीं श्रियं लोके देवदुष्टामुदारां तां पद्मनिमीं शरणमहं प्रपद्ये लक्ष्मीर्मेधस्य तां त्वां वृणे आदित्यवर्णे तमसोऽधिजातो वनस्पतिसवृक्षोऽधिबिल्वः तस्य फलानि तपसा ददस्तु मायान्तराय च बाह्य अलक्ष्मीः उपैतु मां देवसखं कीर्तिस्य मणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिवृद्धिं ददातु मे त्रिभासामालां ज्येष्ठामलक्ष्मीं नाशयम्यहम् अभूतिसमवृद्धिं च सर्वां निर्नुत मे गृहात् गन्धद्वारं दुराधर्षं नित्यपुष्टां करीषिणीम् ईश्वरीं सर्वभूतानां तामिहोपह्वये श्रियं मानसकाममाकोतिं वाचः सत्यमधीमहि पशूनां रूपमन्यस्य मयि श्रेयतां यशः कर्दमेन प्रजाभूता मयि सम्भव कर्दमा श्रियं वासय मे कुले मातरं पद्ममालिनीम् आपः सृजन्तु स्निग्धानि चिक्लेतः पसमे गृहे निजदेवीं मातरं श्रियं वासय मे कुले आर्द्रां पुष्करिणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावः आर्द्रां यः हरिणीं यस्नीं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो महावः ताम् आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं प्रभूतं गावो दास्योस्वाद्विद्धेयं पुरुषानहम् यः शुचिः प्रणप्रयतो भूत्वा जुहयादाज्यमन्यहं श्रियः पच्यत सर्वं श्रीकामः सततं जपेत् आनन्दः कर्दमवच्चैव शुक्लेत इति विश्रुताः ऋषयः ते त्रयः पुत्राः स्वयं श्रीदेवी देवता पद्मासने पद्मपूरो पद्माक्षी पद्मसम्भवे त्वं मां भजस्व पद्माक्षी येन सौख्यं लभाम्यहम् अश्वदायी गोदायी धनदायी महाधने धनं मे जुषतां देवी सर्वकामार्थसाधिके पुत्रपौत्रौ धनं धान्यं हस्तस्वादिगवेरथं प्रजानां भवसि माता आयुष्मन्तं करोतु मां चन्द्राभां लक्ष्मीमीशानां सूर्याभां श्रियमीश्वरीं चन्द्रसूराज्ञ सर्वाभां श्रीमहालक्ष्मीमुपास्महे धनुर्मग्निर्धं वायुर्धनं सूर्यो धनं वसुः धनमिन्द्रो बृहस्पतिर्वरुणं धनमश्नुते वैनतेयं सोमं पिबतो वक्त्रः सोमं धनस्य सोमिनो मह्यं ददातु सोमिनः न क्रोधो न समार्तव्यं न लोभो न कामतिः भवन्ति कृतपुण्यानां वर्थानां श्रीसूक्तं जपेत् सतां वर्षन्तु ते विभावरिद्विभो अभ्रस्य विद्युतः रोहन्तु सर्वबीजान्यव ब्रह्मद्विषोजिहै पद्मालये पद्मदलायताक्षी विश्वप्रिय विष्णुमनोनुकूले त्वत्पादपद्मं मयि सन्निधत्ताम्
यथा पद्मासनस्था विपुलकटकी पद्मभद्रायताक्षी गम्भीरावर्तनाभिस्तनभरसंयुता शुभ्रवस्तोत्तरीया लक्ष्मीर्दिव्यैर्गणैर्मणिगणि खचितैत्साभिधा हेमकुम्भैः नित्यं च पद्महस्ता मम वस्तुगृहे स्वर्गमाङ्गल्ययुक्ता लक्ष्मीं क्षीरसमुद्रराजतनयां श्रीरङ्गधामेश्वरीं दासीभूतसमस्तदेवावनितां लोकैकदीपाङ्कुरं श्रीमन्मन्दकटाक्षलब्धि ब्रह्मेन्द्रगजाधरां त्वां त्रैलोक्यकुटुम्बिनीं सरसिजां वन्दे मुकुन्दप्रियां सिद्धलक्ष्मीर्मोक्षलक्ष्मीर्जयलक्ष्मीर्सरस्वती श्रीलक्ष्मीर्वरलक्ष्मीर्प्रसन्ना मम सर्वदा पराङ्कुशौ पाशमभेदमुद्रां करैर्वहन्तीं कमलासनस्तां पालाटकोटिप्रतिभां त्रिनेत्रां भजेऽहमभ्यां जगदीश्वरीं तां सर्वमङ्गलमाङ्गल्ये दिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके देवी नारायणि नमोऽस्तुते ॐ श्रीमहादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मीः प्रचोदयात् ॐ शान्ति शान्ति शान्तिः गंगा सरस्वती रेवा कावेरी नर्मदा मया देवी तदा शामिलं कुरुष्व मे श्रीमहागौर्यै नमः स्नानं समर्पयामि स्नानानन्तरं शुद्धाचमनीयं समर्पयामि कट्टयुग्नं मया दत्तं परिदेहे कृपां कृत्वा मातर्दुर्गानाशिनी श्रीमहागौर्यै नमः वस्त्रयुग्नं समर्पयामि सौभाग्यसूत्रं वरदे सुवर्णसंयुतं कंठे बध्नामि देवेशी सौभाग्यं देहि मे सदा श्रीमहागौर्यै नमः सौभाग्यसूत्रं समर्पयामि श्रीकण्ठं चन्दनं दिव्यं गन्धाढ्यं सुमनोहरं विलेपनं सुरस्य चन्दनं प्रतिगुह्यतां श्रीमहागौर्यै नमः श्रीगन्धं धारयामि गन्धमानन्तरं कुङ्कुमं धारयामि अक्षतान्दवलाकारान् शालीयां तण्डुलां शुभान् अक्षतानि मया दत्तं प्रीत्यर्थं प्रतिगृह्यतां श्रीमहागौर्यै नमः अक्षतां समर्पयामि हरिद्रारञ्जिते देवी सुखसौभाग्यदायिनी तस्मान् त्वां पूजयाम्यत्र सुखं शान्तिं प्रयच्छ मे श्रीमहागौर्यै नमः हरिद्रासूर्णं समर्पयामि मधं दिव्यं कामिनी कामसम्भवं कुङ्कुमेनार्चिता देवी कुङ्कुमं प्रतिगृह्यतां श्रीमहागौर्यै नमः कुङ्कुमविलेपनं समर्पयामि सिन्धूरमरुणावासं जपाकुसुमसन्निभम् अर्पितं ते मया भक्त्या प्रसीद परमेश्वरी श्रीमहागौर्यै नमः सिन्दूरं समर्पयामि चक्षुर्भ्यां कज्जलं रम्यं सुबहे शान्तिकारकं कर्पूरज्योतिसमुत्पन्नं गृहाण जगदम्बिके श्रीमहागौर्यै नमः नेत्रायो कज्जलं समर्पयामि हारमेखलाकण्डलादिभिः रत्नाढ्यं हिरतोपेतं भूषणं प्रतिगुह्यतां श्रीमहागौर्यै नमः नानाविध आभूषण समर्पयामि माल्यादिकसुगन्धीनि मालत्यादीनि चाम्बिके मया कृतानि पुष्पाणि प्रतिगृह्णीष्वशान्तरी ॐ श्रीगौर्यै नमः श्रीगौर्यै नमः श्रीगौर्यै नमः ॐ श्रीपद्मायै नमः ॐ श्रीशक्त्यै नमः ॐ श्रीमेधायै नमः ॐ श्रीं सावित्र्यै नमः ॐ श्रीं विजयाय नमः ॐ श्रीं जयाय नमः ॐ श्रीं देवसेनाय नमः ॐ श्रीं स्वधाय नमः ॐ श्रीं स्वाहाय नमः ॐ श्रीं मात्रे नमः ॐ श्रीं लोकमात्रे नमः ॐ श्रीं नृत्यै नमः ॐ श्रीं पुष्ट्यै नमः ॐ श्रीं पुष्ट्यै नमः ॐ श्रीं आत्मा कुलदेवतायै नमः ओम श्रीं ब्रह्म्ये नमः ओम श्रीं महेश्वर्यै नमः ओम श्रीं कौमार्यै नमः ओम श्रीं वैष्णव्यै नमः ओम श्रीं वाराह्यै नमः ओम श्रीं इंद्राण्यै नमः ओम श्रीं चामुण्ड्यै नमः ओम श्रीं महागौर्यै नमः ओम
ఓం మహాగౌర్యై నమః నానావిధపరిమళపత్రపుష్పాక్షతాన్ సమర్పయామి. ఓం శ్రీ మంగళగౌరీ అష్టోత్తరశతనామావళిః. ఓం గౌర్యై నమః. ఓం గణేశజనన్యై నమః. ఓం గిరిరాజనాథోదయాయ నమః. ఓం గుహాంబికాయై నమః. ఓం జగన్మాత్రే నమః. ఓం గంగాధరకుటుంబిన్యై నమః. ఓం వీరభద్రప్రసుదే నమః. ఓం విశ్వవ్యాపిన్యై నమః. ఓం విశ్వరూపిణ్యై నమః. ఓం అష్టమూర్తచన్యై నమః. ఓం కష్టదారిద్ర్యశమన్యై నమః. ఓం శివాయై నమః. ఓం శాంభవ్యై నమః. ఓం శాంకర్యై నమః. ఓం బలాయై నమః. ఓం భవాన్యై నమః. ఓం భద్రదాయిన్యై నమః. ఓం మాంగళ్యదాయిన్యై నమః. ఓం సర్వమంగళాయై నమః. ఓం మంజుభాషిన్యై నమః. ఓం మహేశ్వర్యై నమః. ఓం మహేశ్వర్త్యై నమః. ఓం మహామాయాయై నమః. ఓం మంత్రారాధ్యాయై నమః. ఓం మహాబలాయ నమః. ఓం హేమాద్రిజాయై నమః. ఓం హేమవత్యై నమః. ఓం పార్వత్యై నమః. ఓం పాపనాశిన్యై నమః. ఓం నారాయణాంశయాయై నమః. ఓం నిత్యాయై నమః. ఓం నిరీశాయై నమః. ఓం నిర్మలాయై నమః. ఓం అంబికాయై నమః. ఓం మృఢాన్యై నమః. ఓం మునిసంసేవ్యాయై నమః. ఓం మానిన్యై నమః. ఓం మేనకాత్మజాయై నమః. ఓం కుమార్యై నమః. ఓం కన్యకాయై నమః. ఓం దుర్గాయై నమః. ఓం ములిదోషనిధాన్యై నమః. ఓం కాత్యాయన్యై నమః. ఓం కృపాపూర్ణాయై నమః. ఓం కళ్యాణ్యై నమః. ఓం కమలార్చితాయై నమః. ఓం సత్యై నమః. ఓం సర్వమయై నమః. ఓం సౌభాగ్యదాయై నమః. ఓం సరస్వత్యై నమః. ఓం అమలాయై నమః. ఓం అమరసంసేవ్యాయై నమః. ఓం అన్నపూర్ణాయై నమః. ఓం అమృతేశ్వర్యై నమః. ఓం మహిళాగమన సంస్కృతాయై నమః. ఓం సుఖసచ్చిత్సుతారయతాయై నమః. ఓం బాల్యారాధితభూషేషాయై నమః. ఓం భానుకోటిసంధ్యతాయై నమః. ఓం హిరణ్యన్యై నమః. ఓం పరాయై నమః. ఓం సూక్ష్మాయై నమః. ఓం సుకృతశేఖరాయై నమః. ఓం హరిద్రాకుంకుమారాధాయై నమః. ఓం సర్వకాల సుమంగళ్యై నమః. ఓం సర్వభోగప్రదాయై నమః. ఓం సామసికాయై నమః. ఓం వేదాంతలక్షణాయై నమః. ఓం కర్మబ్రహ్మణ్యై నమః. ఓం కామఫలనాయై నమః. ఓం కాశితార్థదాయై నమః. ఓం చంద్రార్కాయతధారంగాయై నమః. ఓం చిదంబరశరీరిణ్యై నమః. ఓం శ్రీచక్రవాసిన్యై నమః. ఓం దేవ్యై నమః. ఓం కామస్వరపత్న్యై నమః. ఓం కమలాయై నమః. ఓం మరారాధిప్రియార్థాగ్యై నమః. ఓం మార్కండేయన వరప్రదాయై నమః. ఓం పుత్రపౌత్ర వరప్రదాయై నమః. ఓం పుణ్యాయై నమః. ఓం పురుషార్థప్రదాయై నమః. ఓం సత్యధర్మరభాయై నమః. ఓం సర్వసాక్షిణ్యై నమః. ఓం శశాంకరూపిణ్యై నమః. ఓం శ్యామలాయై నమః. ఓం బగళాయై నమః. ఓం చండాయై నమః. ఓం మాతృకాయై నమః. ఓం భగమాలిన్యై నమః. ఓం శూలిన్యై నమః. ఓం విరజాయై నమః. ఓం స్వాహాయై నమః. ఓం సుధాయై నమః. ఓం ప్రత్యంగిరాంబికాయై నమః. ఓం ఆర్యాయై నమః. ఓం దాక్షాయిన్యై నమః. ఓం దీక్షాయై నమః. ఓం సర్వభక్తమోఘవ్యామాయై నమః. ఓం శివాభిధానాయై నమః. ఓం శ్రీవిద్యాయై నమః. ఓం ప్రణవాద్యస్వరూపిణ్యై నమః. ఓం శ్రీంకార్యై నమః. ఓం నాదరూపిణ్యై నమః. ఓం త్రిపురాయై నమః. ఓం త్రిగుణాయై నమః. ఓం ఈశ్వర్యై నమః. ఓం సుందర్యై నమః. ఓం స్వర్ణగౌర్యై నమః. ఓం షోడశాక్షరదేవతాయై నమః. దాఢ్యో గంధోత్తమః ఆగ్నేయః సర్వదేవానాం ధూపోऽयं प्रतिगुह्यताम्. శ్రీమహాగౌర్యై నమః. ధూపమాగ్రాపయామి. శ్వేతార్ధవర్తి సంయుక్తం గోకృతేన సమన్వితం దేవం గృహాణ సర్వాణి నామ్యానాధాయని. శ్రీమంగళగౌర్యై నమః. దీపం దర్శయామి. ధూపదీపానంతరం శుద్ధాచమనీయం సమర్పయామి.
समन्वितं मया निवेदितं तुभ्यं नैवेद्यं प्रतिगृह्यतां श्रीमहागौर्यै नमः नैवेद्यं समर्पयामि ॐ भूर्भुवस्सुवः भर्गो देवस्य धीमहि धियो यो न प्रचोदयात् सत्यं त्वास्तेन भक्षिष्यामि अमृतमस्तु अमृतोत्तरणमति स्वाहा ओम प्राणाय स्वाहा ओम अपानाय स्वाहा ओम व्यानाय स्वाहा ओम उदानाय स्वाहा ओम समानाय स्वाहा ओम मध्यपानीयं समर्पयामि अमृताभिधानमति उत्तरापोषणं समर्पयामि हस्तौ प्रक्षालयामि पादौ प्रक्षालयामि शुद्धाचमनीयं समर्पयामि इदं फलं मया देवी स्थापितं पुरतत्तव तेन मे सफलावासिद्धि ते जन्मनि श्रीमहागौर्यै नमः ऋतुफलानि समर्पयामि रूपं महादिव्यम् आगवल्लीदलैर्युतं केदालवङ्गसंयुक्तं ताम्बूलं प्रतिगृह्यतां श्रीमहागौर्यै नमः ताम्बूलं समर्पयामि सदक्षिणताम्बूलं समर्पयामि सदक्षिणताम्बूलं समर्पयामि देहबीजं विभावतो अनन्तपुण्यफलफलमताश्चान्तिं यच्च मे श्रीमहागौर्यै नमः सुवर्णपुष्पदक्षिणार्थीन् समर्पयामि निर्भसम्भूतं कर्पूरं सुप्रदीपितं कुर्वे तस्य महामङ्गलगौर्यै नमः दिव्यकर्पूरं समर्पयामि క్లాసులో వచ్చిన బాగా కదా తీసుకుంటా అనుకుంటా అదొక మాత్రం వస్తుంది అది నాటి లేదులేమ్మా వేరే గిన్నెలో పోస్తా వినాయకుడికి పోసి సమర్పయామి నమస్కరోమి नान्यस्कन्दायनाय विन्दते ओम सहस्रशेषं देवं विश्वाक्षं विश्वशम्भुवं विश्वं नारायणं देवमक्षरं परमं पदं विश्वतः परमान्नित्यं विश्वं नारायणगं हरिं विश्वमे वेदं गुरुसत्त्वविश्वमुपजीवति कथं विश्वस्यात्मेश्वरगुं सर्वं नारायणं महाज्ञेयं विश्वात्मानं परायणं नारायणं परो ज्योतिरात्मा नारायणः परः नारायण परब्रह्मतत्त्वं नारायणः परः नारायण परो ध्यानं नारायणः परः यच्चक्तिं जगत्सर्वं दृश्यते श्रूयते वा अंतर्बहित्य तत्सर्वं व्याप्य नारायणस्थिरः अनन्तमव्ययं कविगुं समुद्रेन्तं विश्वशम्भुवं पद्मभुजवतिकाशगुं हृदयं च यद्धोमुखम् अधो निश्च्य यदस्यान्ते नाभ्यमवतिष्ठति ज्वालमालाकुलं भाति विश्वस्यायतनं महत् तन्तरगुं शरादिस्तुर्लम्बत्याघोषसन्निभम् तस्यान्ते सुसर्गं सूक्ष्मं तस्मिन् सर्वं प्रतिष्ठितं तस्य मध्ये महायज्ञर्विश्वाचिस्वतोमुखः शोग्रभुग्भिर्भुजन्निष्टन्नाहारतिरः तिर्यकोर्ध्वमदस्यायी रश्मयस्तस्य सन्तता सन्तावयति स्वं देहमावादहमलस्तरः तस्य मध्ये वह्निशिरः अनियो व्यवस्थितः नेलतो यदमध्यस्था विद्युत्किल्लेव भास्वरा एवारशोकवत्तन्विवेताभास्वत्यनोपमा तस्या मध्ये परमात्मा व्यवस्थितः स ब्रह्मस्तस्य चन्द्रो सोऽक्षरपरमस्वराट्
योपां पुष्पं वेद पुष्पवान् प्रजावान् पशुवान् भवति चन्द्रमा अपावां पुष्पं पुष्पवान् प्रजावान् पशुवान् भवति एवं वेद योपामायतनं वेद आयतनवान् भवति अग्निर्वामायतनम् आयतनवान् भवति योऽग्नेरायतनं वेद आयतनवान् भवति आपो वा अग्नेरायतनम् आयतनवान् भवति य एवं वेद योपामायतनं वेद आयतनवान् भवति वायुर्वा वामायतनम् आयतनवान् भवति यो वा योरायतनं वेद आयतनवान् भवति आपो वै वायोरायतनम् आयतनवान् भवति एवं वेद योपामायतनं वेद आयतनवान् भवति असो वै तपन्नवाय आयतनं वेद आयतनवान् भवति आपो वा अमुष्यत्तवत आयतनम् आयतनवान् भवति एवं वेद योपामायतनं वेद आयतनवान् भवति चन्द्रमा वा अपामायतनम् आयतनवान् भवति यच्चन्द्रमस आयतनं वेद आयतनवान् भवति आपो वै चन्द्रमस आयतनम् आयतनवान् भवति एवं वेद योपामायतनं वेद आयतनवान् भवति नक्षत्राणि वा अपामायतनम् आयतनवान् भवति यो नक्षत्राणामायतनं वेद आयतनवान् भवति आपो वै नक्षत्राणामायतनम् आयतनवान् भवति य एवं वेद योपामायतनं वेद आयतनवान् भवति पर्जन्यो वा अपामायतनम् आयतनवान् भवति यः पर्जन्यायतनं वेद आयतनवान् भवति अपो वै पर्जन्यस्यायतनम् आयतनवान् भवति य एवं वेद योपामायतनं वेद आयतनवान् भवति संवत्सरो वा अपामायतनम् आयतनवान् भवति यत्संवत्सरस्यायतनं वेद आयतनवान् भवति आपो वै संवत्सरायतनम् आयतनवान् भवति य एवं वेद योपायोक्सुभावं प्रतिष्ठितां वेद प्रत्येव तिष्ठति दीप्तिकिंपरायणं येको युद्धार युद्धेव रेजतीरोदसी उभे पाताद्युक्तोर्लभमाहो अक्षराद्धीतिरुच्यते त्रिपदाद्धारयद्देव यद्यस्तोरेकमुत्तमम् शान्ति शान्ति शान्तिः ॐ राजाधिराजाय प्रसह्यसाधिने नमो वयं वैश्रवणाय कुर्महे समे कामान् ककामाय मह्यं कामेश्वरो वैश्रवणो ददातु कुबेराय वैश्रवणाय महाराजाय नमः ॐ तद्ब्रह्मा ॐ तद्वायुः ॐ तदात्मा ॐ तत्सत्यम् ॐ तत्सर्वम् ॐ तत्त्वो नमः अन्तर्बहिः भूतेषु गुहायां विश्वमूर्तिषु त्वं यज्ञस्त्वं विसत्कारसत्यत्वं यन्दस्त्वं रुद्रस्त्वं विष्णस्त्वं ब्रह्मस्त्वं प्रजापतिः त्वं तदाप आवो ज्योतिरसोऽमृतं ब्रह्मभूर्भुवस्वरोम् ईशानः सर्वविद्यानामेश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मो शिवो मे अस्तु सदाशिवोम् तद्विष्टो परं पदं सदा पश्यन्ति सूरयः सदैवक्षरातनं तद्विप्रासो विपश्यवो जागृहं तत्समिन्दते इष्टोर्यत्परमं पदं पृथगुं सत्यं परब्रह्मपुरुषं कृष्णपिङ्गलं ऊर्ध्वरेतं विरूपाक्षं विश्वरूपाय नमो नमः ॐ नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् ॐ महादेव्यै विद्महे विष्णुभग्नै च धीमहि तन्नो लक्ष्मीः प्रचोदयात् ॐ पुरुषस्य विद्मसहस्राक्षस्य महादेवस्य धीमहि तन्नो रुद्रः प्रचोदयात् ॐ तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् ॐ तत्पुरुषाय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात् ॐ तत्पुरुषाय विद्महे चक्रतुण्डाय धीमहि तन्नो नन्दिः प्रचोदयात् ॐ तत्पुरुषाय विद्महे महासेनाय धीमहि तन्नः षण्मनः
प्रचोदयात् ॐ तत्पुरुषाय विद्महे सुवर्णभक्षाय धीमहि तन्नो गरुडः प्रचोदयात् ॐ वेदात्मनाय विद्महे हिरण्यगर्भाय धीमहि तन्नो ब्रह्म प्रचोदयात् ॐ नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् ॐ वक्त्रजनकाय विद्महे दीक्षितगुंस्ताय धीमहि तन्नो नारसिंहं प्रचोदयात् ॐ भास्कराय विद्महे महद्दितिकराय धीमहि तन्नो आदित्यः प्रचोदयात् ॐ वैश्वानराय विद्महे लेलाराय धीमहि तन्नो अग्निः प्रचोदयात् ॐ कात्यायनाय विद्महे कन्याकुमारी धीमहि तन्नो दुर्गिः प्रचोदयात् ॐ सहस्रहरमहादेवी तदमाला चटास्करः सर्वगुं हतोरमे पापं दुर्वादुस्वप्ननाशनीं कन्नात् परो हन्ति पुरुषः हरि एवनो दुर्गे प्रदतु सहस्रेण शतेन च यासतेन प्रचोषि सहस्रेणि विरोणानि तस्याद्वीक्षते महिमेहंसामयम् अश्वक्रान्ते रथक्रान्ते विष्णुक्रान्ते वसुन्धर शिरसाधारयिष्यामि रक्षस्व मां पदे पदे आकाशात् पतितं सोऽयं यदा गच्छति सागरं सर्वदेव नमस्कारः केशवं प्रतिभुज्यते ॐ शान्ति शान्ति शान्तिः।